ह्रीं अनन्ताय नागाधिपतये अश्वतरनामधेयाय श्वेतवर्णाय अतलादिसप्तलोकेश्वराय चक्रहस्ताय गरुडवाहनाय नमः। ॐ येदो रोचने दिवो ये वा सूर्यस्य रश्मिषु येषामस्सुषदकृतं तेभ्यः सर्पेभ्यो नमः। ॐ सर्पापसर्पभद्रन्ते दूरं गच्छ महायशाः जनमे जययागान्ते आस्तिकवचनं शृणु। आस्तिकवचनं श्रुत्वा यः सर्पो न निवर्तते शतधा भिद्यते मूर्ध्ना गिरिर्वज्रहतो यथा। ॐ एतत्सर्पः शिवकण्ठभूषः लोकोपकाराय भुवं वहन्तः भूतैः समेतः मणिभूषताङ्गः गृहाणपूजां परमं नमो नमः। कल्याणरूपं पणिराजमार्गं नानाफणामण्डलराजमानं भक्त्यैकगम्यं जनताशरण्यं यजाम्यहं स्वकुलाभिवृद्धये। ॐ अश्वतरनागाय विद्महे अनन्तनामधेयाय धीमहि तन्नः सर्पव्यापकः प्रचोदयात्। ॐ नवकुलाय विद्महे विषदन्ताय धीमहि तन्नः सर्पः प्रचोदयात्। ॐ नमस्तु सर्पेभ्यो ये के च पृथिवीमनु येऽन्तरिक्षे ये दिवि तेभ्यः सर्पेभ्यो नमः। ॐ सर्वे नागाः प्रियतां ये केचित् पृथिवीतले ये च हेलिमरीचिस्थाये अन्तरे दिवि संस्थिताः ये नदीषु महानागाः ये सरस्वतीगामिनः ये च वापि तडागेषु सर्वेषु वै नमः। ब्रह्मलोके च ये सर्पाः शेषनागपुरोगमः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकप्रमुखस्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीता प्रसन्ना सन्तु मे सदा। सर्पसत्रे च ये सर्पाः आस्तिकेने च रक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा। प्रलये चैव ये सर्पाः
कर्कोटकप्रमुखाश्चये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वै अरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पार्वतायेषु दरीसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये सर्पाः प्रचरन्ति नमोऽस्तु तेभ्यः सुप्रीतः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः ये सर्पबिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्ताद्या महाबलः नमोऽस्तु तेभ्यं सुप्रीताः प्रसन्नाः सन्तु मे सदा। ॐ नमो मानसायै जरत्कारुण्यगौरी मानसा सिद्धयोगिनी वैष्णवी नागभगिनी शैवी नागेश्वरी तथा जरत्कारुप्रियास्तीकमाता विषहरेति च महाज्ञानयुतश्चैव सा देवी विश्वपूजिता। द्वादशैतानि नामानि पूजाकाले च यः पठेत् तस्य नागभयं नास्ति तस्य वंशोद्भवस्य च। नागभीते च शयने नागग्रस्ते च मन्दिरे नागक्षते महादुर्गे नागवेष्टितविग्रहे इदं स्तोत्रं पठित्वा तु मुच्यते नात्र संशयः नित्यं पठेत्यत्तं दृष्ट्वा नागवर्गापलाम्यते। नागौधं भूषणं कृत्वा स भवेत् नागवाहनाः नागासनो नागतल्पो महासिद्धो भवेन्नरः। ॐ ह्रीं तत्कारिणी मत्कारिणी विषहारिणी विषरूपिणी विषंहना इन्द्रस्य वज्रेण समः। ॐ आं ह्रीं क्रों काक कंक गृध्रोलुका सर्पवृच्छिकादिमहाविषं निर्विषं कुरु कुरु हूं पट् स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं मानसा देव्यै स्वाहा। ॐ हंसः ॐ कुरुकुल्ले फट् स्वाहा। ॐ सुवर्णरेखे कुक्कुटविग्रहरूपिणी स्वाहा। अनन्तं वासुकिं शेषं पद्मनाभं च कम्बलं शङ्खपालं धृतराष्ट्रं तक्षकं काळियं तथा। एतानि नवनामानि नागानां च महात्मनां सन्तानं प्राप्यते सूनं सन्तानस्य च रक्षकाः। सर्वबाधा विनिर्मुक्ता सर्वत्र विजयी भवेत्
सुपर्णं वैनतेयं च नागारिं नागभूषणम् जैवातृकं विशारिं च अजितं विश्वरूपिणीं गरुत्मन्तं खगश्रेष्ठं तार्क्ष्यं कश्यपनन्दनम् एतानि 12 नामानि गरुडं च महात्मना विषात् नास्ति भयं तस्य सर्वत्र विजयी भवेत्। ॐ क्षिपकृशानुभार्या स्वाहा। ॐ श्रीं क्षौं श्रीं गरुडप्रभञ्जय प्रभञ्जय प्रमोदय प्रमोदय वित्राशय वित्राशय स्वाहा। हुं उग्ररूपधर सर्पविषहरं भीषय भीषय सर्वं दह दह भस्मीकुरु भस्मीकुरु स्वाहा। ॐ पक्षि स्वाहा। ॐ ह्रीं ह्रौं ह्रीं भिरुण्डायै स्वाहा। ॐ जूं सूं हूं फट्। ॐ आं आस्तिकमहाऋषये नमः। ॐ नमो भगवते महागरुडाय पक्षीन्द्राय विष्णुवल्लभाय त्रैलोक्यपरिपूजिताय उग्रभयङ्करकालानलरूपाय वज्रनखाय वज्रमुखाय वज्रतुण्डाय वज्रपुच्छाय वज्रपक्षानलशरीराय वज्रदन्ताय ॐ ईं ऐं ॐ ह्रीं महागरुडाय अस्मिन् आविश आविश दुष्टानां विषं नाशय नाशय प्रलोकानां विषं दारय दारय सर्पविषं नाशय नाशय हन हन दह भस्मीकुरु स्वाहा। ॐ नमो अष्टकुलनागभूषणाय शोणितलिप्ताङ्गाय सप्तपातालवासिने जगद्विष्णोद्धरणाय महाशैलविशालगोत्राय अरुणारुणरुचये पुरुषोत्तमवाहनाय विनतानन्दकराय त्रैलोक्य विक्षोभणकारणाय देवदानवगन्धर्वमदमदनाय हन हन विघ्ननाशाय नमः। नमस्ते वैनतेय नमस्ते विहगाधिप पन्नगेश नमस्तेस्तु नमस्ते गरुडाय च। वन्दे पतत्रिणां श्रेष्ठ विनीतानन्दवर्धनं नागान्तकं महाशौर्यं गरुडं विष्णुवाहनम्। तुष्टये पुष्टये चैव सर्वशत्रुजयाय च अपमृत्युजयार्धाय वैनतेय प्रसीद।
అన్ని రకాల కాలసర్పదోషాలు, రాహు కేతు కుజ దోషాలు తొలగుతాయి. వివాహం కాని వారికి వివాహం, ఆరోగ్య ప్రాప్తి, సంతానం లేని వారికి సంతానం ప్రాప్తి కలుగుగాక. ఓం తత్సత్.